ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరింత భక్తి, జ్యోతిష, వాస్తు, రాశి ఫలాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. శ్రీ శివ సహస్రనామ స్తోత్రం. ధ్యానం ధ్యాయే నిత్యం మహేశం రజతగిరినిభం చారు చంద్రావతంసం రత్నాకల్పోజ్వలాంగం పరశుమృగవరాభీతిహస్తం ప్రసన్నం పద్మాసీనం సమంతాత్ స్తుతమమరగణే వ్యాఘ్రకృత్తిం వసానం విశ్వాద్యం విశ్వబీజం నిఖిల భయహరం పంచవక్త్రం త్రినేత్రం. ॐ शिरस्ताणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरप्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्म तपस्वी भूतभावनः उन्मत्तवेष प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रम् च महाश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयम्भूतः आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यस्य निकेतुर्ग्रहो ग्रहपतिर्वरः अत्रिहत्या नमस्कर्ता मृगबाणार्पणो नगः महातपा घोरतपाः अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणम् परमम् तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः काम एव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी बाणहस्तः कपालवान् अशनी शतघ्नी खड्गी पट्टिशी चायुधी महान् स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थ कृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्जपि ऊर्ध्वरेता ऊर्ध्वलिङ्गः ऊर्ध्वशायी नभस्थलः त्रिजटी चीरवासाश्च रुद्रसेनापतिर्विभुः अहश्चरो नक्तञ्चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्चतुष्पदः निशाचर प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपापासः नित्यो गिरिनिभो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुषमो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो। वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगा पीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः हुतासनः सहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली वेणवी पणवी ताली खली कालकटङ्कटः नक्षत्रविग्रहमतिः गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुः विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजो वलचारी च महीचारी सुतस्तथा सर्वतूर्य निनादी च सर्वातोज्य परिग्रहः व्यालरूपो गुहावासी गुहो माली तरङ्गवित् त्रिदशस्त्रिकालधृत्कर्म सर्वबन्ध विमोचनः बन्धनः स्वसुरेन्द्राणाम् युधि शत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वसाधु निषेवितः प्रस्कन्दनो विभागज्ञः अतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वासवोमरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्ग्रहो निग्रहः कर्ता सर्पचीरन्निवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाती हवसखगः रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनकामः अश्रद्धोऽर्धकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्ठिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी जमूस्तम्भन एव च वृत्ता वृत्तकरस्तालः मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गः चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिः महाकर्ता हनौषधः अक्षरम् परमम् ब्रह्म बलवान् चक्र एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो दत्तमित्रजित् वेदकारो मन्त्रकर्ता विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यम् वर्चस्वी धूमकेतनः नीलस्तदाङ्गलुब्धश्च शोभनो निरवग्रहः। स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनाम्। महापादो महाहस्तो महाकायो महायशाः। महामूर्धा महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महोष्टश्च महाहनुः। महानासो महाकम्बुः महाग्रीवश्मशानभाक्। महावक्षा महोरश्च अन्तरात्मा मृगालयः। लम्बनो लम्बितोष्टश्च महामायपयोनिधिः। महादन्तो महादंष्ट्रो महाजिह्वो महामुखः। महानखो महारोम महाकेशो महाजटः। प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः। वृक्षाकारो वृक्षकेतुः अनलो वायुवाहनः। गण्डली मेरुधामा च देवाधिपतिरेव च। अथर्वशीर्षः सामास्यः ऋक्सहस्रामितेक्षणः। यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा। अमोघार्थप्रसादश्च अभिगम्यः सुदर्शनः। उपकारप्रियः सर्वः कनकः काञ्चनच्छविः। नाभिर्नन्दिकरो भावः पुष्करस्तपति स्थिरः। द्वादशस्त्रासनश्चार्जो यज्ञो यज्ञसमाहितः। नक्तं कलिश्च कालश्च मकरः कालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः। भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लश्री शुक्लसम्पन्नः शुचिर्भूतनिषेवितः। आश्रमस्थः क्रियावस्तु विश्वकर्म मतिर्वरः। विशालशाखस्ताम्रोष्टः अम्बुजालः सुनिश्चलः। कपिलः कपिशः शुक्लः आयुश्चैव परोपरः। गन्धर्वो हदितिस्ताक्षः सुविज्ञेयः सुशारदः। परस्वधायुधो देवः अनुकारी सुबान्धवः। तुम्बवीणो महाक्रोधः ऊर्ध्वरेता जलेशयः। उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः। सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धन विमोचनः। सयज्ञारिः सकामारिः महादंष्ट्रो महायुधः। बहुधा निन्दितः सर्वः शङ्करः शङ्करोधनः। अमरेशो महादेवो विश्वदेवः सुरारिः। अहिर्बुध्नो नीलाभश्च चेकितानो हविस्तथा। अजैकपाच्च कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरि धूमकेतुः स्कन्दो वैश्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः। प्रभावः सर्वगो वायुः अर्यमा सविता रविः। उषङ्गुश्च विधाता च मान्धाता भूतभावनः। विभुर्वन्न विभावी च सर्वकामगुणावहः। पद्मनाभो महागर्भः चन्द्रवक्त्रो निलो नलः। बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी। कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः। सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः। देवदेवः सुखासक्तः सदसत्सर्वरत्नवित्। कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः। वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्चदः। सारग्रीवो महाजत्रुः अलोलश्च महोषधः। सिद्धार्थकारी सिद्धार्थः चन्द्रो व्याकरणोत्तरः। सिंहनाथः सिंहदंष्ट्रः सिंहः सिंहवाहनः। प्रभावात्मा जगत्कालः कालो लोकहितस्तरुः। सारङ्गो नवचक्राङ्गः केतुमाली सभावनः। भूतालयो भूतपतिः अहोरात्रमनिन्दितः। वाहिता सर्वभूतानां निलयश्च विभुर्भवः। अमोघः संयतो ह्यस्यो भोजनप्राणधारणः। धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः। गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः। हिरण्यबाहुश्च तथा गुहापालप्रवेशिनाम्। प्रकृष्टारी महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। महागीतो महानृत्यो हप्सरो गणसेवितः। महाकेतुर्महाधातुः नैकसानुश्चरश्चलः। आवेदनीय आदेशः सर्वगन्धः सुखावहः। तोरणस्तारणो वातः परिधिपतिकेचरः। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः। निज आत्मा सहायश्च देवासुरपतिपतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च सुषाढश्च ध्रुवोध हरिणो हरः। वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापतः। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः। अक्षश्च रथयोगी च सर्वयोगी महाबलः। समाम्नायो समाम्नायः तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कसः। रत्नप्रभूतो रत्नाङ्गो महार्णवनिपानवित्। मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणोऽधिरोहश्च शीलधारी महायशाः। सेनाकल्पो महाकल्पो योगो युगकरो हरिः। युगरूपो महारूपो महानागहनो वधः। न्यायनिर्वपणपादः पण्डितो ह्यचलोपमः। बहुमालो महामालः शशीहरसुलोचनः। विस्तारो लवणकूपः त्रियुगः सफलोदयः। त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः। बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः। निवेदनः सुखाजातः सुगन्धारो महाधनुः। गन्धपाली च भगवान् उत्थानः सर्वकर्मणाम्। मन्धानो बहुलो वायुः सकलः सर्वलोचनः। तलस्तालः करस्ताली ऊर्ध्वसंहननो महान्। छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयक्रमः। मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः। हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात्। सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः। सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत्। पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः। ब्रह्मदण्ड विनिर्माता शतघ्नीपाशशक्तिमान्। पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः। गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः। अनन्तरूपो नैकात्मा तिग्मतेजा स्वयम्भुवः। ऊर्ध्वगाता पशुपतिः वातरंहा मनोजवः। चन्दनी पद्मनालाग्रः सुरभुत्तरणो नरः। कर्णिकार महास्रग्वी नीलमौलिः पिनाकधृत्। उमापतिरुमाकान्तो जाह्नवीधृत् उमाधवः। वरो वराहो वरदो वरेण्यः सुमहास्वनः। महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः। पीतात्मा परमात्मा च प्रेतात्मा प्रधानधृत्। सर्वपार्श्वमुखस्त्रक्षः धर्मसाधारणो वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। साध्यर्षिः वसुरादित्यः विवस्वान् सवितामृतः। व्यासः सर्गः सुसङ्क्षेपो विस्तरः पर्ययो नरः। ऋतुः संवत्सरो मासः पक्षः सङ्ख्या समापनः। कलाकाष्ठा लवा मात्राः मुहूर्ताः क्षपाक्षणाः। विश्वक्षेत्रम् प्रजाबीजम् लिङ्गमाद्यस्तु निर्गमः। सदसद्वक्यमव्यक्तम् पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं ह्लादनश्चैव ब्रह्मलोकपरागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वः देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मात्मसम्भवः उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजोऽमरः ईजो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः गुहकान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रू राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो अचिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। इति श्रीमन्महाभारते अनुशासनपर्वणि दानधर्मपर्वणि महादेव सहस्रनामस्तोत्रं सम्पूर्णम्। यदक्षर परभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ॐ शान्ति शान्ति शान्तिः। వీడియో చూసినందుకు ధన్యవాదములు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ బటన్ క్లిక్ చేయండి. మరిన్ని వీడియోలు పొందాలంటే దయచేసి సబ్స్క్రైబ్ చేయండి. మీ సూచనలు సలహాలు తప్పక తెలియచేయండి.